ओ अग्नेन्द्रदैतमन्देश ओम अग्निजवारुणतनु धृतशक्तिहेति विसङ्ग परिस्थितमुदार सुवर्णमाला ज्वालाकलापविषाधिकृत सर्वगात्रं सचिन्तयेदखिलसिद्धिविधानपात्रम् अग्निदिग्देवताभ्यो चरणारविन्दे। नारायण जगदीश जमदिग्देवता पूजायामि ब्रह्माय नमः, दण्डस्ताय नमः, चन्द्रभैरवाय नमः, गोराय जोगिनीभ्यो नमः, दुर्गाचत्राय नमः, तक्षकनागाय नमः, मेधानागिनीभ्यो नमः, तीर्थयाजुगाय नमः, चतुर्वेदाय नमः, जमदिग्देवताभ्यो स्वाहा। अकालं भयङ्करतरं महिषादिरूढं कृष्णमुसदण्डकरमम्बुदरावगात्र कल्हारसारसदृशारुणलोचनं तं मुदुकृष्णभूष्यमनुचिन्त्य करतु पूजा। जमदिग्देवताभ्यो चरणारविन्दे पुष्पाङ्गलि समर्पयामि। नैऋताय नमः, भगवताय नमः, भगवताय नमः, दिव्यपुत्राय नमः, विजययोगिनीभ्यो नमः, कर्कटनागाय नमः, शिवदानागिनीभ्यो नमः, नैऋता दिग्देवताभ्यः स्वाहा। ॐ रक्षाधिपं कपिलवरतुललोचनं तं नीलोत्पलाभ्य वपुषं सकृपाणपाणे द्रष्टा कराळवदनमुसवसरनिविष्टं मुदुकृष्णभूष्यमनुचिन्त्य करतु पूजा। नैऋतादिग्देवताभ्यं चरणारविन्दे पुष्पं समर्पयामि। वरुणाय नमः, काकस्ताय नमः, उन्नतभैरवाय नमः, धार्मिकराय नमः, भयानकयोगिनीभ्यो नमः, नागाय नमः, दिग्धनागिनीभ्यो नमः, द्वापरयुगाय नमः, सामवेदाय नमः, ब्रह्मदिग्देवताभ्यः स्वाहा। ॐ जानधूपं नवसुधांशुकरावदातं मुकुताङ्कुराभरणजालविलोभनीया स्थूलं कृते भुजगवासवभासमान मारूढ्यमूर्तमकरं स्मरतं मनीषे। भूर्भुस्वः वरुणदिग्देवताभ्यो चरणारविन्दे समर्पयामि। वायवे नमः, रुद्राय नमः, कपालिभैरवाय नमः, कराळिचक्राय नमः, गर्भस्थायोगिनीभ्यो नमः, नीलनागाय नमः, हेतुहकिनागिनीभ्यो नमः, वायुदिग्देवताभ्यो स्वाहा। ॐ धूम्रं द्युते ध्वजकरं हरिणादिरूढं गूढं समस्तजगतावपुरं तरेश आकम्बमान निखिलाभरणाभिराम सचिन्तये पवनमार्गेण तं त्रविज्ञा। वायुदिग्देवताभ्यं चरणारविन्दे पुष्पाङ्गलि समर्पयामि। कुबेरो देवता कुबेर दिग्देवता पूजायामि कुबेराय नमः, सर्वस्ताय नमः, विजयभैरवाय नमः, एकादशराय नमः, आलयायोगिनीभ्यो नमः, उत्तराय नमः, नेत्रानागिनीभ्यो नमः, अथर्वेदाय नमः, कलायुगाय नमः, कुबेर दिग्देवताभ्यः स्वाहा। ॐ गन्धर्वजक्षवरलक्ष्य निषेव्यमानौ हेमं द्युतिः निजकरेण गदा दधानौ आपिङ्गलोचनमदं भ्रमुरा भ्रमेकमारुह्य जन्तुमनुचिन्तयतां कुबेर। कुबेर दिग्देवताभ्यो चरणारविन्दे। गौतम जगदीश ईशान दिग्देवता पूजायामि योगः भूर्वस्य ईशानाय नमः, त्रिशूलस्त्राय नमः, नारायणाय नमः, भीमपुत्राय नमः, योगिनीभ्यो नमः, वामकनागाय नमः, आशूलं गबाळमभिजोग निजोगमुद्रा हस्तैर्दधानमरुणं वृषभादिरूढ नेत्रत्रयलसितमिन्दुकिरीटमौळी ध्याये मनोहरिण विभूषितदेहमीशं भूर्भुवस्वैशानदिग्देवताभ्यः चरणारविन्द पुष्पाङ्गलि समर्पयामि। ब्रह्मणे नमः गन्धो नम पुष्पाणि बहुषटाः दक्षे दण्डाख्यमाणं करकमितरतौ भीतिमुरुचै दधानौ पाणौ करतसुराभं कुशकनककरं कुक्षिलक्ष्यतरीय आश्रम ते चर्च्यमाणे श्रुतिजलितचतो वक्रमाध्वजमीडे ब्रह्माणं विश्ववन्द्यं विषविशदमः प्रभुहंसराजाधिरूढ ब्रह्मदिग्देवताभ्यः चरणारविन्दे पुष्पाङ्गलि समर्पयामि। धूप स्वाहा दीप स्वाहा इन्द्रविदार हवे हवे सुभव सूरमिन्द्रं हयामि शुक्रं पुरोहितं स्वस्ति न भगवधात्त इन्द्र इन्द्रादि दिग्पाल देवताभ्यो नमः तथाविहितं मृततुल्यनविदं स्वाहा नविदं ते आचमन्नं सदा प्रणादि पञ्चमुद्रायं प्रदर्शे क्रमिकं ते आसनं भुजं ते पुष्पाञ्जलि गृहीत्वा ओं चतुरविचित्रं शङ्खचक्रासिहस्त विशदकमलनेत्रं नागलोकादिनाथं दशशतमणिमालं क्रूमजानं विशाल तव शुभदहनाय पुष्पमेकं ददामि। भूर्भुवस्वनन्दादि दिग्बाणेभ्यं।